ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषः शिवतमा शिवं बभूवते धनुः। शिवाचरव्याय तपतया नो रुद्रमृडया। या ते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाचन्तमया गिरिशन्ताभिषाकसीः। यामिषुं गिरिशन्तहस्ते विवर्ष्यस्तवे। शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतो। शिवेन वचसा त्वा गिरिसाक्षा वदामसि। यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो। अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको। अहेगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो अरुणवुत बभ्रुः मङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेडयीमहे। असव्यो वसत्पतिनीलग्रीवो विलोहितः। उतैनं गोपा अदृशन्नदृशन्नुदहार्यः। उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोज्यां। याश्च ते हस्त इषवः पराता भगवो वपाम्। अवतत्यदनुस्त्वं सहस्राक्षसिते शुधे। निषीर्य शिल्यानां मुखा शिवो नः सुमना भवाम्। विज्यं धनुःकपद्धिनो विशल्यो बाणवागुम् उताम्। अनीसन्नस्येषव आभुरस्य निषङ्गतिः। या ते हेतिर्मीडुष्टमहस्ते बभूवते धनुः। तयास्मान् विस्वतस्त्वमयक्ष्मया परिभुजाम्। नमस्ते अस्त्वायुधाय नातताय धृष्णवे। उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुदिस्तवारे अस्मन्निदेहितं। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमो। नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो। नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो। नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो। नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो। नमो भवस्य हेत्यै जगतां पतये नमो। नमो रुद्राय तताभिने क्षेत्राणां पतये नमो। नमः सूताय हन्त्याय वनानां पतये नमो। नमो रोहिताय स्थपतये वृक्षाणां पतये नमो। नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो। नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो। नमो विच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो। नमः कृष्णवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो। नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो। नमो निषङ्गिन श्रुतिमते तस्कराणां पतये नमो। नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो। नमो निचेरवे परिचरायारण्यानां पतये नमो। नमः श्रुकाविभ्यो जिगागुं सद्भ्यो मुष्णतां पतये नमो। नमोऽस्सि मध्यो नक्तञ्चरद्यप्रकुन्तानां पतये नमो। नमो विष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो। नम इषुमध्यो धन्वाविभ्यश्च वो नमो। नम आतन्वानेभ्यः प्रतिधानेभ्यश्च वो नमो। नम आयश्चद्यो विषयद्भ्यश्च वो नमो। नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो। नम आसीनेभ्यः शयानेभ्यश्च वो नमो। नमः स्वपद्यो जग्रद्भ्यश्च वो नमो।
नमस्तिष्ठद्यो दावद्यश्च वो नमो नमः सवाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्तृगुंहतेभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्य अक्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो हृदकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्यो धन्वकृद्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने चौयुक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय शेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे साजिराय च नमः सेघ्र्याय च सेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्बाय च नमो च कन्याय च बुध्न्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुसेनाय च सुरथाय च नमः सूराय च वभिन्दते च नमो वर्मिने च वरोधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृचाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने शेषुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैसन्ताय च नमः कोप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईद्र्याय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेध्याय च कूल्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्थरणाय च नमः आतार्याय च लाध्याय च नमः सस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नम इरिन्याय च प्रपथ्याय च नमः क्युगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ट्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सोर्म्याय च
नमः पर्ण्याय च पर्णसद्ध्याय च नमोपगुरमाणाय चाभिघ्नते च नम आखिलते च प्रखिलते नमो भक्किरिकेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहितां येषां पुरुषाणामेषां पशूनां मावेर्मा रोमो येषां किञ्चन ममतु या ते रुद्रशिवातनो शिवा विश्वाहवेशजी शिवा रुद्रस्य भेषजीतया नो मृडजीवसे इमागुं रुद्राय तवसे कबद्धिने क्षयद्वीराय प्रबरामहे मतिम् यदा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रो तनोमयस्कृधि क्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अद्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ये गोग्नवतपूरुषघ्ने क्षयद्वीराय सुं नमस्मेते अस्तु रक्षा च नो अधिशदेव ब्रूह्यथा च नः शर्म यच्चद्विवरः स्तुहि श्रुतं गर्तसदैयुवानं मृगन्नभीममुपहन्तुमुग्रं रुडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरगायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकायतनयाय मृडय मीडिष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदागहि विकीर्तविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवत्पराचीना मुखाकृधिं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वधन्वानि तन्मसीम् अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठा दिवगुं रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकाशक्कबद्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पतिरक्षय ऐलवृधा युयुधः ये तीर्थानि प्रचरन्तु शुकावन्तो निषङ्गिनः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्याय्येऽन्तरिक्षे ये दिवि येषामन्नं वातो वरुषमिश्रवस्तेभ्यो दश प्राशेर्दश दक्षिणा दश प्रतीशेर्दशोदीशेर्दशोद्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यश्च नो द्वेष्टितं वो जम्भे दधामि त्रयम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतातु यो रुद्रो अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुस्तु हि यस्विषुदन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वा महेशौ मनसाय रुद्रन्नमो ओभिर्देवमसुरन्तु वस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्करः अयं मे विश्वभे एषजोयगुं शिवाभिवर्जनः एते सहस्रमयितुं पास्यामृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा प्राणानां ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ॐ शान्तिः शान्तिः शान्तिः।
ॐ आज्ञा विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः द्युम्नैर्वाजे विरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतिश्च मे सुरश्च मे श्लोकश्च मे श्रावश्च मे सुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे व्यानश्च मे शिश्च मे चित्तञ्च म आदितञ्च मे वाक्च मे मनश्च मे शुचुश्च मे स्वत्तञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जरा च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे वश्च मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तुषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणं च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भोषश्च मे सुखञ्च मे सुपतञ्च म रुद्धञ्च म रुद्यश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे चञ्च मे मयश्च मे प्रियञ्च मे णुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे दुतश्च मे विश्वञ्च मे महच्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे शीलञ्च मे लयश्च व्रतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे निमित्तञ्च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्क्ष मे सुनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधुश्च मे सग्दिश्च मे सपीतिश्च मे कृशश्च मे वृष्टिश्च मे जैत्रञ्च मे उद्विद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे भौच मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे भूयवाश्च मे अन्नञ्च मे क्षुच मे व्रेहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्ध्याश्च मे कल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे तपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे वीरुदश्च मे ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञक्लपन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुस मे वसतिश्च मे कर्मस मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्दश्च मे सोमश्च मे इन्दश्च मे सविता च मे इन्दश्च मे सरस्वती च मे इन्दश्च मे पूषा च मे इन्दश्च मे बृहस्पतिश्च मे इन्दश्च मे मित्रश्च मे इन्दश्च मे वरुणश्च मे इन्दश्च मे त्वष्टा च मे इन्दश्च मे धाता च मे इन्दश्च मे विष्णुश्च मे इन्दश्च मे स्नौ च मे इन्दश्च मे मरुतश्च मे इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च मे इन्दश्च मे अन्तरिक्षञ्च मे इन्दश्च मे द्यौश्च मे इन्दश्च मे दिशश्च मे इन्दश्च मे मूर्धा च मे इन्दश्च मे प्रजापतिश्च मे इन्दश्च मे अगुंसश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च पागुंसश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रा वरुणश्च मे आश्रश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मृतुग्रहाश्च मे दिग्राह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारुयोजनश्च मे यज्ञश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सुषश्च मे सवसाश्च मे ग्रावाणश्च मे स्वरवश्च प्रवाश्च मे धिथवने च मे द्रोणरथश्च मे वायुव्यानि च मे पोतवृश्च मे आदवनीयश्च मे आग्नेयेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशिताश्च मे वृतश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे धितिश्च मे द्यौश्च मे सक्वरीरङ्गुलयोधिश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे होरात्रयोः दृष्ट्या बृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्सा च मे त्रयविच्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चविच्च मे पञ्चवी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे
हस्तौ हि च मोक्षा च मे वसा च वृषभश्च मे वेहश्च मे नड्वाञ्च मे धेनुश्च व आयुर्युवतां प्राणो यज्ञेन क्लपतामपानो यज्ञेन क्लपतां यानो यज्ञेन क्लपतां चक्षुर्यज्ञक्लपतागस्रोत्रै यज्ञेन क्लपतां मनो यज्ञेन क्लपतां वा यज्ञेन क्लपतामात्मा यज्ञेन क्लपता यज्ञो यज्ञेन कल्पताम् एका च मे तस्सच्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे शतदश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च कृतश्च शुभश्च मूर्धा च व्यस्न्यश्चान्द्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च यदा देवहुर्मनुर्यज्ञने बृहस्पतिरुक्तामदानि सुगुंसद्विश्वे देवास्सोक्तवाच पृथिवीमातर्मामाहि गुंसेर्मधुमनुष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवरिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकुं शुश्रूषेण्या मनुष्येयभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्तिः शान्तिः शान्तिः।